मित्राणि नमः संस्कृताय सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः अमितः। भारत वियट्नामेन सह द्विपक्षीय वार्ता नवदेहली। भारतस्य प्रधानी श्री नरेंद्र मोदी आगस्ट प्रथम दिनांके वियट्नामस्य फलं मिन्चिन वर्येण सह वार्तालापम् अकरोत्। द्विपक्षीय वार्तालापानन्तरं नायकद्वयं वियट्नाम देशस्य न्हाटांग नगरस्य दूरसंचार विश्वविद्यालये अमूर्तरूपेण सेनातन्त्रांशोद्यानम् उद्घाटयताम्। भारतस्य वियट्नामस्य च सहकार्यपरियोजना अस्ति। भारतेन परियोजनायाः कृते 5 कोटि रूप्यकाणां धनराशि अनुदान सहायता प्रदत्ता अस्ति। सीमा शुल्क क्षमता निर्माणं, कृषि संशोधन, शिक्षा, समुद्रीय सुरक्षा, औषध संयंत्रं तथा च न्याय क्षेत्रेषु च सहकार्यस्य कृते उभयपक्षाभ्यां सहमतिपत्रेषु हस्ताक्षरं कृत्वा आदान प्रदानं कृतम् आसीत्। श्रोतारः अग्रे सरामः। बहुराज्येषु धारावृष्टिः अनुवृत्ता। नवदेहली राष्ट्र राजधान्याः नवदेहल्याः ITO राजघाट मदर डायरी गणेश नगरान्य प्रदेशेषु मार्गाः जलावृताः। गाजीपुरे एका महिला स्वस्याः 3 वर्षीय पुत्रेण जलपूर्णयुत कश्मलनालिकायाः पतित्वा पतित्वा मृता। पूर्वदेहल्याः मयूरविहार प्रदेशे सलवान स्थानके 47+1.5 मिलीमीटर वृष्टि संजाता। हिमाचल प्रदेशस्य कुलू शिमला मंडलेषु संजाते मेघस्फोटे द्वयोः मरणं भूत्वा 50 जनाः अदृश्याः जाता। कर्णाटके पोलली समीपे अम्मुंजे ग्रामस्य 8 गृहेषु नदी जलं प्राविशत्। तहसीलदार अर्चना भट्ट निर्देशानुसारम् अग्निशामकदलं मंडल प्रशासनस्य साहाय्येन कुटुम्बरक्षणं प्रचलत् अस्ति। जले अवकरराशिः प्लवते इति रक्षणस्य कार्याचरणे व्यत्ययो जायमानोऽस्ति। उडुपी मंडले दिनत्रयतः वर्षा नैरन्तर्येण प्रचलत्। कार्कलोपमण्डले महद्वृष्टिः भूत्वा शाम्भवी नद्या सह सर्वनद्यः पूरिताः प्रवहन्ति। शाम्भवी नदी असदृशं प्रवाहं सम्मुखीकुर्वती वर्तते। कानिचन गृहाणि, आपणाः, सहस्राधिकाः नारिकेलवृक्षाः धराशायिनः अभवन्। कानिचन गृहाणि उद्ध्वस्तानि इति ज्ञायते। श्रोतारः अग्रे सरामः। केरल राज्ये जलप्रलयः। तिरुवनंतपुरम केरल राज्यस्य वयनाडु प्रदेशे सोममंगल बुधवारयोः अतिवृष्ट्या जलप्रलयः संजातः इव केचन ग्रामाः गिरिमृत्तिकायां मग्नाः। केचन प्रवाहे नामावशेषीकृताः। 200 मनुष्याः मृताः। केषाञ्चन स्थितिर्गतिर्वा न ज्ञायते। आरक्षकाः, सैनिकाः, वैद्याश्च वर्णितानां रक्षायै चिकित्सायै च बहुधा परिश्राम्यन्ते। प्रधानमंत्री श्री नरेंद्र मोदी परिस्थितिं ज्ञात्वा शोक संतप्तः अवदत्। अस्मिन् संकट समये संदर्भे केरल प्रजानां क्षेमाय केंद्र सर्वकारः सर्वं साहाय्यं ददाति इति। वृष्टिः सततं वर्षन्ति, परिहारकार्येषु विघ्नं करोति। समीपस्थानि राज्यानि च साहाय्यं कर्तुं यथाशक्ति प्रयत्नमानानि सन्ति। वृष्टिः विरमतु, जनाः पशवश्च सुखं जीवन्तु, भगवान सर्वान् रक्षतु इति सुधर्मा प्रार्थ्यते। प्रिय श्रोतारः बन्धवश्च, अद्यतनीय सर्वाः मुख्यवार्ताः अत्रैव समाप्यन्ते। मिलामः पुनः भिन्नवार्ताभिः सह श्वः। तावत् मङ्गलं भवतु। जयतु संस्कृतं, जयतु भारतं। नमो नमः।